शेषस्वरूपेण भवितुं नेच्छन्ति। तत्तु वयम् आलोकयितुमपि शक्नुमः वीडियो ओन्नल्ल। तथा हि लोके किमर्थं तस्य विरोधः इति चेत् शेषरूपेण भवितुं कोऽपि न वाञ्छति। शेषरूपेण स्थितिः इति चेत् तत् स्वातन्त्र्यहानिरूपम् इत्येवं रूपेण भावयामः। वस्तुतः तत्रैव स्वातन्त्र्यं भवति। परतंत्र स्वातन्त्र्यमस्ति खलु, तत् अवगन्तुं शक्यं न भवति, परन्तु तत्रैव सुखं वर्तते। परन्तु लोके तत्र सुखमिति न भावयन्ति। वस्तुतः लौकिकजीवनेऽपि शेषरूपेण यत्र वयं भवामः तत्रैव सुखम्। यथा भृत्यः शिष्यः तत्कृते सुखं, तेन स्वतन्त्ररूपेण किमपि चिन्तनीयं नास्ति, यदुक्तं तत् कर्तव्यम्। परन्तु योऽयं यजमानो भवति तत्कृते प्रत्येकमपि चिन्तनीयं, विचिन्त्यैव सर्वं वक्तव्यं, विचिन्त्यैव सर्वं शिष्यस्य कृते उपपादनीयं, तदेव सः करोति। अतः स्वकीयचिन्तनेन सह परस्यापि चिन्तनं सततम् अनेन भाव्यम्। अतः याजमान्यपदे एव दुःखं वर्तते, भृत्यादिपदेषु, शिष्यादिपदेषु, छात्रादिपदेषु दुःखं नास्ति। परन्तु लोके एवं नास्ति। अहं कथम् अन्यतन्त्रः भवामि? बाल्यादारभ्य शरीरसहिताः सर्वेपि स्वतन्त्राः एव भवितुम् इच्छन्ति। गर्भात् बहिरागतः शिशुरपि स्वतन्त्रः एव भवितुम् इच्छति। यावत् शीघ्रम् अहं स्वतन्त्रो भवामि इत्येव शिशुरपि भावयति। मातरमपि शीघ्रं परित्यज्य स्वतन्त्ररूपेणैव चलितुम् अभिलषति शिशुः। तदेव वयं लोकेऽपि प्राणिवर्गे सर्वत्रापि आलोकयामः। प्रत्येकोऽपि जन्तुविशेषः स्वतन्त्रो भूत्वा बहिर्गन्तुमेव इच्छति, अन्यतन्त्रं न वाञ्छति। शेषरूपेण तु अन्यतन्त्रं दुःखम् इत्यपि भावयति। तदधीने किमर्थं मया स्थेयम्? अहं तु मदधीनः एव स्थास्यामि। मदीयम् अन्नपानादिकं मया एव सम्पाद्यते। मदीयम् अन्यस्मै अपि न यच्छामि, मया सम्पादितम्। एवं स्वातन्त्र्ये एव सुखम्, अन्यतन्त्रे दुःखम् इत्याकारकः एव भावः लोके सर्वत्रापि ओतप्रोतरूपेण व्याप्तः। स्पष्टयति। यदिदम् अन्यशेषतैत्वम् आत्मनः स्वरूपम् इत्येवं रूपेण शास्त्रेषु वेदान्तेषु उपपाद्यते, तद्दासतैकरसता इत्येवं रूपेणापि उपपाद्यते।
दासत्वं रसरूपम् इत्येवं रूपेण, परन्तु तत् लोकविरुद्धं खलु। सर्वेषामेव चेतनानां स्वातन्त्र्यमेव इष्टतमं दृश्यते। स्वातन्त्र्यमेव इष्टतमं तदेव लोके दृश्यते। पारतन्त्र्यं तु दुःखतरं, केवलं दुःखं न, दुःखतरं दुःखतममपि कदाचित्। अत एव कुटुम्बेऽपि जनाः स्वतन्त्ररूपेणैव भवितुम् इच्छन्ति। सर्वेषां कृते स्वतन्त्ररूपेण भवितुं गृहेऽपि समुदिते गृहेऽपि पृथक् प्रकोष्ठादयः अपेक्षिताः। केचन तु पृथक् पृथक् पाकादिकमपि कुर्वन्तः स्वतन्त्ररूपेण भवन्ति। तावत्पर्यन्तं स्वातन्त्र्ये एव सुखम् इत्येवं रूपेण लोके आलोकनं भवति। केवलं मनुष्येषु विवेकिषु इति न, सर्वत्रापि अस्ति। प्राणिजन्त्वादिषु अपि चेतनसामान्ये एव एतादृशः धर्मः आलोक्यमानः वर्तते। अतः शास्त्रमपि बहुत्र कथयति, प्रमाणं दर्शयन्ति। पारतन्त्र्यं दुःखतरं, स्वातन्त्र्यम् इष्टतमं। स्मृतिरपि वक्ति, तत्रापि मनुस्मृतिः। सर्वं परवशं दुःखं, सर्वमात्मवशं सुखं। मद्व्ययार्थं मत्समीपे क्षादिकं रूप्यकं भवति चेत् अहं स्वतन्त्रः सुखी। अन्याधीनो भूत्वा अन्यं पृष्ट्वा मया मदीयं धनं व्ययीकर्तव्यं, तदानीं दुःखम्। मया किमर्थं प्रष्टव्यं, धनं तु मदीयं भवेत्। अतः सर्वेपि स्वतन्त्ररूपेण स्वकीयं धनं सुखसाधनभूतम् अर्जयितुमेव प्रवृत्ताः, सम्पादयितुमेव प्रवृत्ताः भवन्ति। यावदपेक्षितं तावत् स्वकीयं स्वकोशे एव स्थापयन्ति, अन्येभ्यः न यच्छन्ति। एवं प्राणिजातमपि सर्वं स्वकीयं स्वकोशे स्वसमीपे स्थापयन्ति। यावत्पर्यन्तं स्वकीयं सुखं पूर्णं न भवति तावत्पर्यन्तम् अन्यस्मै न यच्छन्ति अपि। वयं तु मनुजाः, अस्माकं सुखं पूर्णं भवति चेदपि वयम् अन्यस्मै न यच्छामः। श्वस्तनस्य कृते श्वस्तनसुखाय परश्वस्तनसुखाय मासान्ते सुखं मत्कृते भवतु इति अस्माकं कोशे एव स्थापयामः। एवं रूपेण सहजरूपेणैव सर्वत्रापि लोके परवशत्वं दुःखरूपम् इत्येवं रूपेण वर्तते। दासः इति चेत् तदानीं परवशः, दासस्वरूपं सुखं कथं भवति, दुःखरूपमेव खलु भवेत् इति आक्षेपस्य भावः। न केवलं तावदेव, मनुस्मृतौ अन्यत्रापि प्रोक्तं सेवाश्ववृत्तिराख्याता। सेवायां भवति इति चेत् दासभावेन भवति, तदीय अधीने भवति, तदानीं तत् किं श्ववृत्तिः, श्वानस्य वृत्तिः। यथा श्वानं शुनकः यजमानस्य अधीने एव भवति, सः यच्छति चेदेव तेन खातव्यं, सः ताडयति चेत् अनेन ताडनमपि स्वीकर्तव्यम्। अतः यजमानाधीनेन भाव्यम् इति चेत् श्वानवृत्तिरूपमेव खलु भवति। अतः सेवा स्ववृत्तिराख्याता। तस्मात् तां
परिवर्जयेत् स्ववृत्तिं परिवर्जयेत् शुनकरूपेण भवितव्यं नास्ति खलु अस्माभिः स्वतन्त्ररूपेण भाव्यम् अतः स्ववृत्तिः सेवावृत्तिः कथमपि परिवर्जयेत् इत्येव श्रुत्युपब्रह्मणभूता स्मृतिः तत्रापि मानवं स्मृतिः चेत् तस्य अत्यन्तं प्राधान्यम् स्मृतीनां मानवं स्मृतम् इत्येवं रूपेणैव उच्यते स्मृतीनां मध्ये परमप्रमाणभूता उत्तमा उत्कृष्टा स्मृतिः इति चेत् का चेत् मनुस्मृतिः तत्रैव अभिहितम् यद्वै किञ्चन मनुरभवत् तद्भेषजम् इत्यर्थः। यद्वै किञ्चित् मनुर्वदति तद्भेषजम् मनुः उपपादयति चेत् तत् वैद्यरूपम् औषधरूपम् अतः स एव वदति सेवा स्ववृत्तिः तस्मात् त्वां परिवर्जयेत् इत्यपि वदति दास्यभावं दूरे स्थापयतु इत्येव वदति पश्यन्तु परन्तु दासभावः सुखं तत् आत्मनः स्वरूपं स्वभावः इति तु वेदान्तः ब्रवीति अतः श्रुति विरुद्धस्यैव उपपादनम् इति अङ्गीकर्तव्यम् अथवा दासभावः यो वर्तते सः दुःखरूपः इत्येव ग्राह्यः खलु इत्येवं रूपेण प्रबले पूर्वपक्षे आगते पादयन्ति आचार्याः तदेतत् अनधिगतदेहातिरिक्तात्मस्वरूपाणां शरीरात्माभिमानिनां विजृम्भितम् एवं रूपेण विजृम्भणरूपेण उपपादयन्ति खलु सेवाश्ववृत्तिः इति तत् शरीरात्मभावानां अभिमानिनां शरीरमेव आत्मा इत्येवं रूपेण येषु अभिमानं भवति तेषाम् इदम् उद्घोषादिकम् ते एव एवम् उपपादयन्ति यावत्पर्यन्तं शरीरे आत्मभावः भवति तावत्पर्यन्तमेव स्ववृत्तिः भवति सेवा शरीर अतिरिक्तम् आत्मानं यावता जानाति तदनन्तरं तु स्ववृत्तिः न भवति सेवा अपि तु आत्मनः स्वरूपं भवति दास्यभावः स्पष्टयन्ति अनधिगतदेहातिरिक्तात्मस्वरूपाणां विजृम्भितम् ये परम आत्मानं देहात् अतिरिक्तं न भावयति न चिन्तयति नावगच्छति तादृशः एव एवं चिन्तयति सत्यं सर्वं परवशं दुःखं सर्वं आत्मवशं सुखं कदा एतस्य शरीरस्य पोषणे यदि आत्मपोषणं तदानीं तु दास्यभावेन भवेत् आत्मानं सः जानीयात् तदानीमेव आत्मपोषणं कर्तुं शक्नोति किमिति जानीयात् आत्मानं एतत् शरीरापेक्षया अतिरिक्तं विजानीयात् एषः जीवः आत्मा केवलं एतस्मिन् जन्मनि एतत् शरीरे समागतः इदम् आश्रयरूपेण उपादाय उपासनादि साधनार्थं परमपुरुषस्य अनुसन्धानार्थं समागतः आत्मा एतत् शरीरमेव न एतस्य शरीरस्य पोषणं कर्तव्यम् एतस्य शरीरस्य विषयभोगादिकं कारयितव्यं तदानीं तु
अन्यवशेन स्थितिः दुःखाय भवति। एतत् शरीरस्य परिरक्षणमेव यदि मुख्यं लक्ष्यं तदानीम् अस्माभिः स्वतन्त्रेण भाव्यं, पृथक् गृहादिकं कर्तव्यं, पृथक् धनकनकादिकम् आर्जनीयं, पृथक् रूपेण सुख साधन सम्पत्त्यादीनां व्यवस्थादिकं कर्तव्यम्। अतः लोके भवति खलु मत्कृते पृथक् बङ्ग्ला, भवत्कृते पृथक् बङ्ग्ला, मत्कृते पृथक् ज्ञानं, तत्कृते पृथक् ज्ञानं, मत्कृते महान् पृथक् प्रकोष्ठः, सुव्यवस्थित प्रकोष्ठः, त्वत्कृते अन्यत्, तदधीने अहं न स्थास्यामि। एतत् शरीरेण न स्थास्यामि, यतोहि एतस्य शरीरस्य परिरक्षणं तेन सह मत्कृते क्लेशाय भवति। यदि आत्मनः एव परिरक्षणं विचिन्तितम्, आत्मानं शरीरापेक्षया प्रपंचे विद्यमान सुख साधनाद्यपेक्षया, प्रपंचे विद्यमान निखिल वस्त्वपेक्षया पृथक् रूपेण चिन्तयति, भिन्न रूपेण चिन्तयति, ज्ञान स्वरूप रूपेण चिन्तयति, नित्य रूपेण चिन्तयति। आत्मा तु नित्यः, इदं शरीरं तु अनित्यम्। इदानीम् आगतम् एतस्य कृते, पूर्वमपि नासीत्, अग्रेपि न भविष्यति इदं शरीरम्। अतः ये परम् एतत् शरीरमेव आत्मा इति चिन्तयति, शरीरे एव आत्मभावः भवति, शरीरस्य परिरक्षणे एव पूर्णरूपेण समाकुलाः भवन्ति, तादृशानां कृते इदं किं सर्वम् आत्मवशं सुखं, सर्वं परवशं दुःखं, तस्मात् तां परिवर्जयेत् इत्यादिकं तु शरीराधारेण प्रतिपादितम्। तु लोके सर्वत्रापि जन्तु जातेष्वपि प्राणिष्वपि स्पष्टयन्ति, शुनक वराहादिष्वपि कृमि कीटादिष्वपि वयम् आलोकयामः। तेषां कृते तु विवेको नास्ति। विवेकाभावात् शरीरमेव आत्मानं जानन्ति, अतः तत्परिरक्षणे एव भवन्ति, तत्परिरक्षणमेव सुखम् इत्येवं रूपेण भावविशेषो भवति। अतः एतत् परिरक्षणार्थमेव पृथक् व्यवस्थादिकं कुर्वन्ति, एतत् परिरक्षणार्थमेव औषधालयादिकमेव अनवरतं गच्छन्ति, एतत् परिरक्षणार्थमेव देश विदेशादिकमपि उपचारार्थं गच्छन्ति, आत्मोपचारार्थं कुत्रापि न गच्छन्ति, यत्र गन्तव्यं तत्रापि न गच्छन्ति। आत्मयात्रायाम् अस्माकं श्रद्धा एव नास्ति, शरीरयात्रायामेव श्रद्धा। अतः एतादृश भ्रमः लोके जायते। सर्वम् आत्मवशं सुखं, सर्वं परवशं दुःखं, तस्मात् सेवा स्ववृत्तिराख्याता, तस्मात् तां परिवर्जयेत् इत्याकारकः अभिप्रायः, भावः, चिन्तनं सर्वमपि आयाति। तद् लौकिकानां कृते भवति, नाम शरीरात्मभावः येषु वर्तते तेषां कृते एव भवति। अतः स्पष्टयति, शरीरात्मभावानां एतादृशं विजृम्भितम् अनधिगत देहातिरिक्त आत्मस्वरूपाणां एतद् विजृम्भितम्। देहात् अतिरिक्त रूपेण आत्मानं ये न अधिगच्छन्ति तेषामेव एतादृशं विजृम्भणम्।
किमिति एतादृशं विजृम्भणमिति एतादृशः वैभवः किमिति सेवाश्ववृत्तिराख्याता इति अधिकादधिकमुद्घोषयन्ति परन्तु आत्मानं देहात् अतिरिक्तरूपेण ये जानन्ति समस्त प्रपञ्चात् भिन्नरूपेण जानन्ति तेषां कृते तु न तमिमं भावं स्पष्टयति। तथा हि शरीरं हि मनुष्यत्वादिजातिगुणाश्चय पिण्डभूतं स्वतन्त्रं प्रतीयते। एतत् शरीरे अभिमानमागच्छति। सर्वप्रथमम् अहं मनुष्यः इति प्राणि जन्तु जाताद्यपेक्षया स्वाम् अतिरिक्तं भावयति। अहं गृहात् बहिः स्थातुं शुनकः इत्येव वयमपि भावयामः। नाय् पोल वीदिल तूङ्गुर्तुकार्दा इत्येवं रूपेणैव चिन्तयामः। शरीरमेव आत्मा इति विचिन्त्यैव एषः भावः आयाति। मनुष्यत्वजातिः, ब्राह्मणत्वजातिः, प्राणित्वजातिः, ब्राह्मणेष्वपि आन्तरिकजातिः, पुनः वैष्णवजातिः, मण्डयं क्रीडनजातिः, एवं एवं यावदपेक्षितं तावत् संकोचं प्राप्नोति एषः। कुतः? एतस्य कर्म आधारितस्य शरीरस्य प्रारब्ध कर्माधारितस्य शरीरस्य परिरक्षणार्थम्। अतः मनुष्यत्वादि जाति गुणाश्रय पिंडभूतमिदम्। अत्र जातेः आश्रयोऽस्ति, गुणस्य आश्रयोऽस्ति, वर्णाश्रयः वर्तते। तदाश्रयभूतम् इदं पिंडभूतं शरीरम्। अतः इदं स्वतन्त्रं प्रतीयते। यावान् गुणविशेषः अस्माभिः अस्मिन् आलोक्यते तावान् अयं देहः अन्येभ्यः भिन्नो भवति, अन्येभ्यः भिन्नो भवति। भिन्नो भवति इति चेत् कोऽर्थः? तेभ्यः भिन्नः इति चेत् तेभ्यः अयं स्वतन्त्रः इति तादृशं स्वातन्त्र्यं मिथ्याकारकम् अस्मिन् शरीरे प्रतीयते। अतः एव तस्मिन्नेव अहम् इति संसारिणां प्रतीतिः। अहम् इत्येवं रूपेण अहङ्कारभावः एतस्मिन् शरीरे जात्यादिगुणविशेषस्य आश्रयणेनैव भवति। आत्माभिमानं जायते। आत्माभिमानो यादृशः तदनुगुणैव पुरुषार्थप्रतीतिः। आत्मानुगुणः यादृशः तादृशः एव पुरुषार्थः। आत्माभिमानं शरीरे अस्ति चेत् शरीरानुगुणपुरुषार्थः एव भवति। आत्माभिमानं यावत् विस्तृतं भवति तावत् पुरुषार्थेऽपि विस्तारः भवति। अर्थ्यमानं पृथक् स्थितिरूपं न इति एषः स्वतः चिन्तयति। अतः स्पष्टयति, दर्शयन्त्यपि। पश्यन्तु, लोकेऽपि प्राणिनः वर्तन्ते। सिंहः अस्ति, व्याघ्रो अस्ति, वराहः अस्ति, मनुष्यः अस्ति, यक्षः अस्ति, राक्षसः वर्तते। सिंहत्वं, व्याघ्रत्वं, मनुष्यत्वं, यक्षत्वं, राक्षसत्वं, पिशाचत्वम् इत्यादि जातिः
तत्तदनुगुण अभिमानादिकं तेषु तेषु अतः पिशाचादि शरीरादिकं भिन्नं वायवीयं शरीरं तेषां यक्षराक्षसानां शरीरं भिन्नं सिंहव्याघ्रादीनां शरीरं भिन्नं स्त्रीणां शरीरं भिन्नं पुरुषाणां शरीरमपि भिन्नं वस्तुतः आत्मा इति चेत् स्त्री आत्मा पुरुषात्मा इत्येवं रूपेण विवेको नास्ति स्त्री शरीरमाश्रित्य विद्यमानः आत्मा शरीरम् आश्रित्य विद्यमानः आत्मा जीवः एवं खलु वक्तव्यम् शरीरे एव स्त्रीपुंभेदः अपि आत्मनि तादृशः भेदः अपि नास्ति आत्मा इत्येव आत्मा तस्य स्वरूपं किमिति चेत् ज्ञानमेव स्वरूपम् अतः एव उच्यते खलु विज्ञानघन आत्मा सत्यं ज्ञानमनन्तं ब्रह्म एतस्य जीवस्य स्वरूपं किमिति चेत् आनन्दः ज्ञानं स्वरूपं न तु एतादृश जात्याद्याश्रयत्वं एतदीयं स्वरूपं तदानीमेव संकोचो भवति तत्र कारणं किम् इति चेत् कर्म आद्य विद्याश्रित अन्य पापरूप कर्मणा प्रग्रथितः अयं जीवः स्वकर्मानुगुणं भिन्न भिन्न शरीरादिकं प्रविशति तदानीं संकोच भावं प्राप्नोति कः स्वशरीरान्तः एव भवति तमेव स्वां भावयति अतः अन्येभ्यः विरक्तः भिन्नः स्वतन्त्ररूपेण भावयति सिंहोऽपि एवं वराहोऽपि एवं मनुष्योऽपि स्वां प्राणिभ्यः भिन्नरूपेण एव पश्यति परन्तु तत्कृते एकः विवेकः प्रदत्तः बुद्धिः अनुगृहीता अतः बुद्ध्या एषः चिन्तयितुं शक्नोति तेषां कृते तादृशचिन्तनशक्तिरपि नास्ति विवेकः अपि न भवति विवेकी एव एषः मनुष्यः वेदशास्त्रादीनां सम्बन्ध अभावे अविवेकी रूपेणैव भवति स्वशरीरान्तर्वर्तित्वेन रूपेण स्वां स्वतन्त्रं भावयति भिन्नरूपेण स्वतन्त्ररूपेण तदेव लौकिकाः कुर्वन्ति शरीरपरिरक्षणार्थमेव तावत् विजृम्भणादिकं कुर्वन्ति लोके वयं पश्यामः शरीरपरिरक्षणार्थं क्रियमाणं विस्तारमेव लोकस्य विकासः इत्येवं रूपेणापि भावयामः तदाधारेणैव तत्तद्देशस्य विकासादिकमपि विचिन्त्य प्रमाणीकरणमपि कुर्मः एषः देशः विकसितः एषः देशः न विकसितः सुख साधन संपत्त्यादीनामेव केवलं विस्तारं कृत्वा तदाधारेण तच्चिन्तनम् अतः भारतीय संस्कृतौ एव केवलम् एतादृशं विचिन्तनं वरीवर्ति
यद् वस्तुतः अपेक्षितं तत्तादृशं चिन्तनम् एतस्मात् दर्शनादेव अवाप्तुं शक्यते। अतः सर्वं परवशं दुःखं सर्वं आत्मवशं सुखम् इत्यादि निखिलमपि वाक्यं केवलं शरीराद्यात्मभावेनैव आगतम्। स्वपत्नी पुत्रादयः एव एकं पृथक् शरीरम् इत्येवं रूपेण ये भावयन्ति सर्वं ते आत्मवशं सुखमिति किं चिन्तयन्ति? स्वपत्नी पुत्राद्यधीनत्वेन रूपेण यद्वर्तते तदेव सुखमिति भावयन्ति। अतः एव पृथक् गृहादिकं कल्पयन्ति, पृथक् यानादिकं कल्पयन्ति, पृथक् व्यवस्थादिकम्। अस्माकं चतुर्णां पञ्चशानां द्वयोः मध्ये एव एतद् भवेत् इति भावयन्ति। अतः एषः वाक्यविशेषः यो समागतः सः शरीरात्मभावादि प्रापञ्चिकसुखाधारेण समागतः। नाम शरीरपरिरक्षणार्थं क्रियमाणसुखविशेषसाधनविशेषादीनाम् आधारेण आगतः। यदा तु आत्मचिन्तनं भवति नाम एषः आत्मा एतस्मात् पांचभौतिकात् शरीरात् सर्वथा भिन्नः ज्ञानस्वरूपः एतस्य जीवस्य आत्मनः पूर्वपूर्व जन्मादिष्वपि सम्बन्धोऽस्ति उत्तरोत्तरेऽपि एषः स्वकर्मानुगुणजन्मादिकम् अवाप्नोति इत्यादिकं चिन्तनम् एतदात्मविषयकं येषां कृते भवति एतदात्मानं सर्वथा सुखिनं भाव्यम् इत्येवं रूपेण ये परं चिन्तयन्ति तत्तादृशानां कृते तत् वाक्यं नास्ति। ते एवं विजृम्भितं न कुर्वन्ति इत्यभिप्रायः। अतः पश्यन्तु देवदानवस्त्री पुंसव्यवस्थितात्माभिमानानां तत्र व्यवस्था आत्माभिमाने दानवशरीरेषु दानवानां कृते आत्माभिमानम्। अतः देवैः सह ते सर्वदा कोलाहलादिकं कुर्वन्ति। पुंसां कृते स्वशरीरे आत्माभिमानम्। अतः ये ते स्त्रीभिः सह सर्वदा विवादादिकं कुर्वन्ति। वदन्त्यपि भवत्याः स्त्रियः भवद्भिः सर्वैरपि भवतीभिः स्त्रीभिः पुरुषतन्त्रेणैव भाव्यं वयं तु स्वतन्त्राः अस्मदधि आधीन्ये भवद्भिः भाव्यं भवतीभिः भाव्यम् इति सर्वदा विवादादिकं कुर्वन्ति। अतः एतत् सर्वं शरीराधारेण खलु भवति। व्यवस्थितात्माभिमानानां सुखानि व्यवस्थितानि। सुखमपि परस्परं भिन्नं भिन्नं भवति। पश्यतु यत् स्त्रियः कृते सुखं तत् पुरुषस्य कृते न, यत् दानवस्य कृते सुखं तत् देवस्य कृते दुःखं भवति, देवस्य कृते यत् दुःखं तत् दानवस्य कृते सुखं भवति। प्राणिनां मध्येपि यद् व्याघ्रस्य कृते सुखं तदेव शुनकस्य कृते सुखमिति नास्ति, मनुष्यस्य कृते सुखमिति नास्ति। मत्कृते यत् सुखं तत् तत्कृते दुःखं भवति। मनुष्याणां मध्येपि मत्कृते यत् सुखं तत् अन्यस्मै दुःखाय भवति। यथा प्रातः शीघ्रं पञ्च उषः काले उत्थानं कर्तव्यं तत् मत्कृते दुःखं,
भवत्कृते सुखम् तथा व्यक्तिविशेषदृष्ट्यापि परस्परं भावयामः चेदपि पश्यामः चेदपि सुख दुःखम् इत्याकारकं निखिलमपि परस्परविरुद्धमेव भवति अतः एतत् सुखम् एतत् दुःखम् इत्यादिकं निखिलमपि तत्तत् शरीराधारितम् अभिमानाधारितम् यदि मत्कृते एतस्मिन् शरीरे अभिमानं तदानीं तत् मत्कृते सुखम् अन्यत् मत्कृते दुःखम् शरीरात्माभिमानं वर्तते अतः आत्मचिन्तनं मत्कृते दुःखं भवति ये परं योगिनः आत्मचिन्तनरताः तेषां कृते शरीरविषयकचिन्तनमित्याकारकं तु सर्वथा तुच्छम् एव ते वदन्ति इदं शरीरं तु आयाति गच्छति कथम् आयाति गच्छति इति चेत् शिरोगतकेशादिवत् शिरसि केशोऽस्ति अद्य वर्तते श्वः मुण्डनं क्रियते पुनः आयाति मुण्डनं कृत्वा पुनः नाशं करोमि पुनः आयाति यावद् वेगेन केशादिकम् आगत्य निर्गच्छन्ति तथा इदं शरीरम् इत्याकारकं भिन्न भिन्न रूपेण आगत्य गच्छति आत्मनः कर्मानुगुणमेव एतत् सर्वं प्राप्तं भवति अतः आत्मचिन्तकानां कृते एतत् शरीरम् इत्याकारकं तद्विषयकचिन्तनम् इत्याकारकं तद्विषयक सुखादि विचिन्तनमित्याकारकं सर्वथा तुच्छम् तस्मात् पश्यन्तु आत्माभिमानानुगुणपुरुषार्थव्यवस्था अतः तदर्थमेव पुरुषैः अर्थ्यते यत्र अभिमानं तदनुगुणं पत्नी पुत्रादिषु आत्माभिमानं वर्तते तर्हि तदर्थं पुरुषार्थव्यवस्था क्रियते केवलं मत्कृते न मत्पुत्रस्य कृते मत्पौत्रस्य कृते मत्पत्न्यै इत्यादि रूपेण धनकनकादीनां सङ्ग्रहं करोति वदति अपि मम सम्बन्धोऽस्ति किम् अहं करिष्यामि मम तु दायित्वं भवति खलु एतेषां परिरक्षणमपि अतः एतावता धनेन न भवति अतः अर्जनीयं भवति अतः तत्र गच्छतु देशान्तरं गच्छतु क्षेत्रान्तरं गच्छतु इत्येवं रूपेण आप्रातः रात्रिपर्यन्तम् इतस्ततः अटत्येव सर्वम् आत्माभिमानानुगुणं भवति आत्माभिमानं यावत् विस्तारितं तावत् मन्दिरस्य कस्यचित् मठस्य महन्त् भवति पीठाधिपतिः भवति तदानीं तदीयम् अटनादिकं तदनुगुणं विस्तारितं मम तु परिरक्षणादिकं क्लेशाय न भवति मच्शिष्य प्रशिष्याः सर्वे वर्तन्ते मदधीनाः झीकाः संसारिणः वर्तन्ते एतेषां सर्वेषां च परिरक्षणं कर्तव्यम् एतावत् संख्याकानां छात्राणां परिरक्षणं भवेत् अस्माकं समाजः एव विस्तृतः समाजः तेषां कृते मार्गदर्शनादिकं मया प्रदेयम् अतः विदेशादिकं गत्वा संगृह्य आनयामि तदानीमेव मठपरिरक्षणं भवति अतः एकं वाक्यं वर्तते सन्यासिनोऽपि दधते महतीं धनाशाम् किमिति शिष्यजन परिरक्षण चिन्तया शाटीति शाश्वत உம்ல ரெக்கார்ட் ஆயிட்டு இருக்குதானே எந்த ஸ்டார்டிங் கொஞ்சம் இல்ல
परवाइल्ल शाटीति शाश्वत मठोपधिकल्पनेति शिष्य जन परिरक्षणेति सन्यासिनोऽपि दधते महतीं धनाशाम् कृते तु केवलम् अशन वसन वसत्यादिकं भिक्षया भवति परन्तु भिक्षापि मया सर्वेषां हस्तात् स्वीकर्तुं न शक्यते यतोहि मदीयः आचारः भिन्नः एव एतादृशः एव मत्कृते भिक्षां यच्छेत् अतः तत्कृते मया व्यवस्था कार्या तदर्थं धनादिकम् अपेक्षते अहमपि मठाधिपतिः अहं कथं पृथक् मार्गे भवितुमिच्छामि यद्यपि अहं परमहंसः परिव्राजकः तथापि मत्कृते तु मठः तु अपेक्षितः खलु भगवदाराधनार्थं तदर्थं धनादिकमर्जनीयमिति कृत्वा सोऽपि धनार्जनमेव करोति नाम एतस्य सन्यासी शरीरस्य परिरक्षणम् एतत् क्रमेणैव भवितव्यम् इत्येवं रूपेण मया आयोजनं कृतं चिन्तितं व्यवस्थापितं परंपरया एवं रूपेण परिरक्षितम् अतः धनकनकादीनां च सर्वेषाम् आर्जनादिकं निखिलम् अपेक्षितं भवति शिष्यजनाः मदीयाः विस्तृत संसाररूपेण विद्यमानाः अतः तेषां मार्गदर्शनं मदीयं दायित्वं भवति अन्यथा मया किमर्थं सन्यासः स्वीकार्यः मठाधिपतिरूपेण किमर्थं मया भाव्यं भावितं तु भावितमेव खलु अतः मया मदीय संसार परिरक्षणार्थं तावत् धनकनकादिकम् आर्जनीयं भवति इति कृत्वा यावद् अभिमानं विस्तृतं भवति तावत् एतस्य आत्माभिमान विस्तार आधारेण अस्माकं मठः तन्मठात् स्वतन्त्रः भवेत् एवं स्वतंत्र भावना इत्याकारका अपि तत्र तत्र विस्तृत रूपेण भवति यावता कुटुंबचिन्तनं विश्वकुटुम्बः इत्येवं रूपेण भवति तावता एतदीय दृष्टि विस्तारः एव न भवति एवं रूपेण भूत्वा वसुधैव कुटुम्बकमिति चिन्तनं भूत्वा एषः स्वस्य परिरक्षणमिति चेत् आत्मनः परिरक्षणमिति संभाव्य विश्वात् संपूर्णात् स्वाम् आत्मानं भिन्नरूपेण यदा भावयति तदानीमेव आत्माभिमानम् इत्याकारकम् आत्मान्तर्भूतं भवति ज्ञानस्वरूपरूपस्य तस्य आत्मनः परिरक्षणम् इति भवति चेत् केवलं दास्यता अवतिष्ठते तदपि भगवद्दास्यता स्वव्यतिरिक्त समस्तदास्यता अतः स्पष्टे तस्मात् आत्माभिमानानुगुणपुरुषार्थव्यवस्था इत्येवं रूपेण विद्यमानत्वात् आक्षेपस्य समाधानं व्यवस्थितं सर्वं समाहितम् आत्माभिमानं यावत् भवति तावत् पुरुषार्थव्यवस्था भवति अतः अत्र सर्वं परवशं दुःखम् इत्याकारकम् आगच्छति आत्मा इत्याकारकः एष एक एव इत्येवं रूपेण भवति चेत् तदानीम् एषः आत्मा जीवः ज्ञानस्वरूपः सः शरीरात् भिन्नः पत्नी पुत्र कनकादिभ्यः भिन्नः देशात् भिन्नः ग्रामात् भिन्नः संपूर्णरूपेण अयम् अन्यः नास्ति अस्मिन् जीवात्मनि जाति गुणाद्याधारितो भेदः
स्त्रीपुं भेदोऽपि नास्ति, केवलं ज्ञानस्वरूपः। शुनकवराहादिष्वपि विद्यमानः जीवः ज्ञानस्वरूपः एव। केवलं स्वकीय प्रारब्ध कर्म अनुभवार्थं तत्र शरीरे तस्य प्रवेशः। तदानीं एतदीयं ज्ञानं विस्तारितं भवति। तदेव विजन् विस्तारः, दृष्टि विस्तारः इत्येवं रूपेण उच्यते। अतः स्पष्टयन्ति आत्मनः स्वरूपं किमिति चेत् ज्ञानैकाकारं देवादिदेह विलक्षणं देवतिर्यं मनुष्य स्थावरादिरूपेण यत् देहादिकं भवति तेभ्यः तादृश देहात् सर्वथा विलक्षणमिदं ज्ञानैकाकारं स्वरूपम्। सर्वथा भिन्नम्। तच्च परशेषतैकस्वरूपम् एतद् ज्ञानस्वरूपमात्मा तस्य किं क्वालिटी गुणः शेषत्वम्। एकदृष्ट्या तु ज्ञानस्वरूपमपि आनन्तरिकं, शेषत्वं तु प्राथम्यम् एव। एतस्मिन् जीवे शेषत्वं प्रधानम् उत ज्ञानं प्रधानम् इत्येवं रूपेण जिज्ञासायां सत्यां तादृश जिज्ञासा शंका परिहारार्थम् असकृत् भाष्यकाराः अटित्वा तिरुक्कोट्टियूर्नम्बि सकाशात् गोष्ठीपूर्णात् उपदेशमपि अवाप्य शेषत्वमेव प्रधानं। ज्ञातृत्वे सति शेषत्वं न, शेषत्वे सति ज्ञातृत्वं जीवस्य स्वरूपम् इत्येवं रूपेण स्पष्ट उपपादनम् कुर्वन्। पूरेशाः तत् स्थाने स्थिराः तिष्ठन्ति, न लिखन्ति। भाष्यकारास्तु गुरवः, अतः तेषां समीपेऽपि किमपि प्रत्युत्तरं न यच्छन्ति। नाम एतत् पूर्वाचार्यसम्मतं न खलु इति एतेषां स्थितौ लेखने लेखिनी स्थिरा भवति, अग्रे न गच्छति। यदा च भाष्यकाराणां मुखारविन्दात् मातृत्वे सति शेषत्वम् इत्येतस्मिन् स्थाने शेषत्वे सति ज्ञातृत्वं जीवात्मस्वरूपमित्यायाति, तदानीं ते लेखनं कुर्वन्ति। अतः पूर्वाचार्याभिमत विवेक प्रदाने एव एते सर्वेपि पूर्वाचार्याः कुशलाः। तद्विरुद्धम् एकमपि वाणी विलासादिकं कुत्रापि निगदितमेव न भवेत्। एतादृशः एषः आत्मा देहादि विलक्षणः ज्ञानैकाकारः, तस्य तु परशेषत्वमेव स्वरूपम्। आत्माभिमानं यावत् वर्तते तावत् तु पुरुषार्थ प्रतीतिः, सुख प्रतीतिः। आत्माभिमानं शरीरे अस्ति चेत् एतावदेव सुख प्रतीतिः। पत्नीपुत्रादिषु गृहस्थे भवति चेत् तावत्पर्यन्तं पुरुषार्थ प्रतीतिः। समाजसेवकाः वर्तन्ते, तेषां तु स्वस्वसमाजपर्यन्तम् आत्माभिमानं भवति, ग्रामपर्यन्तम् आत्माभिमानं भवति, देशपर्यन्तम् आत्माभिमानं भवति। ते तदर्थमेव प्रयत्नरताः भवन्ति, तत्रैव स्थिराः भवन्ति।
एव जनसेवा जनार्दन सेवा इत्येतावत्पर्यन्तम् उपपादयन्ति। ये परं केवलम् आत्मोपासकाः योगिनः तर्हि ते ग्राम जनसेवादि विरोधिनः इत्येवं रूपेण नाभिप्रायः। कदापि ते विरोधिनः न, तेषां तु लक्ष्यं भिन्नं, तेषां लक्ष्यं भिन्नम् इत्येव अर्थः। तेषां तु जनसेवा लक्ष्यं, एतेषां तु परमात्मसेवा लक्ष्यं। परमात्मसेवारूपेणैव जनसेवायां तु तेषां कृते विरोधो नास्ति। अतः वेदान्तिनः अध्यात्ममार्गिणः कदापि लोकसेवा विरोधिनः इत्येवं रूपेण चित्रणम् अस्माभिः न कर्तव्यं, न भाव्यम्। यथावस्थित आत्माभिमाने तदनुगुणैव पुरुषार्थ प्रतीतिः। आत्मा कः इति चेत् उपपादयति श्रुतिः। आत्मा अमलः शुद्धः ज्ञानमयः, प्राचुर्यार्थे मयटे ज्ञानमयः, ज्ञानप्रचुरः, ज्ञानाधिकः, ज्ञानघनः, ज्ञानस्वरूपः, अमलः शुद्धः मलरहितः। मलादिकं कदा भवति? संसारसम्बन्धेन भवति। इति स्मृतेः ज्ञानैकाकारता प्रतिपन्ना। पतिं विश्वस्य इत्यादि श्रुतिगणैः परमात्मशेषतैकाकारता पश्यन्तु। विश्वस्यैव सः पतिः इति चेत् विश्वान्तर्भूतः जीवः ज्ञानस्वरूपः आत्मा तस्यापि पतिः, अतः तस्यैव अयं शेषः। विश्वस्य पतिः सः नारायणः परमात्मा, तर्हि एषः जीवः तमेव पतिरूपेण गृह्णाति। कः? ज्ञानस्वरूपः आत्मा, शुद्धः आत्मा, अमलः आत्मा, संसार संबंध विरहितः आत्मा, नाम मुक्तः आत्मा, केवलं भगवच्छेषः। परमात्मशेषतैकाकारता च प्रतिपादिता। अतः सिंहव्याघ्रादिशरीराभिमानवत् स्वतन्त्रात्माभिमानोऽपि कर्मकृत विपरीतात्मज्ञानरूपो वेदितव्यः। स्वतन्त्रात्माभिमानं वर्तते चेदपि तत् कर्मकृतात्माभिमानवदेव भिन्नम्। अहं जीवः आत्मा स्वतन्त्रः इति भवति चेत् परमात्मतन्त्रो न। तादृश स्वतन्त्रात्माभिमानमपि यथा प्रपञ्चे सिंहव्याघ्रादिषु शरीराधारित आत्माभिमानं तथा स्वतन्त्रात्माभिमानं, नाम परमात्मतन्त्रत्वम् अपि एतस्मिन् नाधिगच्छति इति चेत् तत् कर्मकृत आत्माभिमानवदेव एकमात्माभिमानम्। आत्मा स्वतन्त्रात्माभिमानेन विद्यमानः आत्मा परमात्मलोकं न गच्छति, मोक्षं नाधिगच्छति, स्वतन्त्ररूपेण एकस्मिन् कोणे अत्रैव तिष्ठति। एतस्मात् प्रपञ्चात् बहिरागतः परन्तु परमात्मलोकं न प्रविष्टः, मध्ये वर्तते कुत्रचित् ट्रान्सिट्। इतो भ्रष्टः ततो भ्रष्टः।
अतः स्पष्टयन्ति स्वतन्त्रात्माभिमानं वर्तते परन्तु कर्मकृत विपरीतात्मज्ञानरूपः विपरीतात्मा चेत् आत्मनः स्वरूपं भगवच्छेषत्वरूपं तत् नाधिगच्छति एषः परमात्मापेक्षयापि स्वतन्त्ररूपेण भावयति यथा सिंहव्याघ्रादयः स्वां स्वशरीरान्तर्भूतत्वेन रूपेण स्वतन्त्रात्माभिमानेन भावयन्ति तथा इत्यर्थः अतः विपरीतात्मज्ञानस्वरूपः इत्येवं रूपेण भवति इत्यभिप्रायः अतः कर्मकृतमेव परमपुरुषव्यतिरिक्तविषयाणां सुखत्वम् परमपुरुषव्यतिरिक्तविषयाणां सुखत्वम् इत्याकारकं यद्वर्तते तत्सर्वमपि कर्मकृतमेव सुखत्वम् अतः एषः तेषां किमस्ति तत्र अत एव तेषाम् अल्पम् अस्थिरत्वं च अल्पत्वम् अस्थिरत्वं च अत एव तेषाम् अल्पत्वम् अस्थिरत्वं च एते स्थिराः न भवन्ति शरीराभिमानिनः अतः तेषां कृते तत् सर्वं स्थिरमपि न भवति परमपुरुषस्यैव स्वत एव सुखत्वम् परमपुरुषः स्वतः सुखी जीवः स्वतः सुखी न परमात्मशेषतया सह सुखी परमात्मैकशेषत्वम् अतः तदेव स्थिरम् अनवधिकातिशयं च तदेव परं ब्रह्म स्थिरं तदेव अनवधिकातिशयं स्थिरं तत् अतिशायितं स्थिरत्वं तस्य तदधीनत्वेन रूपेण स्थिरत्वं एतस्य जीवस्य यद्यपि ज्ञानस्वरूपः परन्तु स्वतन्त्ररूपेण तस्य स्थिरत्वं नास्ति तदधीनत्वेन रूपेण एव एतस्य स्थिरत्वम् अतः अनवधिकाधीयं तत् सुखम् इत्येतत् अवगमयितुमेव परं ब्रह्म परमात्मा एतस्मात् जीवात् कथं भिन्नः इति वक्तुमेव कं ब्रह्म खं ब्रह्म इत्युक्तं खं नाम सुखं सुखं ब्रह्म सुखस्वरूपं ब्रह्म अनवधिकात् सुखस्वरूपं ब्रह्म जीवः तदधीनत्वेन रूपेण सुखस्वरूपः कं ब्रह्म आनंदो ब्रह्म सत्यं ज्ञानम् अनन्तं ब्रह्म आनन्दः तत्स्वरूपम् एतस्य तु जीवस्य आनन्दः तदधीन आनन्दः तदनुगृहीत आनन्दः तद्दास्ये तदधीने विद्यमान आनन्दः एतस्य ब्रह्म व्यतिरिक्तस्य कृत्स्नस्य वस्तुनः स्वरूपेण सुखत्वाभावः कर्मकृतत्वेन च अस्थिरत्वं भगवता पराशरेण उक्तं ब्रह्म व्यतिरिक्तं निखिलमपि सर्वथा सुखं न भवति स्वरूपेण सुखं न भवति अन्याधीनमेव सुखस्वरूपत्वं एतेषाम् सुखं दुःखं निखिलमपि व्यक्तिशः भिन्नं भवति नरकं मत्कृते यन्नरकं तत् भवत्कृते स्वर्गरूपं भवेत्
भवत्कृते तु स्वर्गरूपं तत् अन्यस्य कृते नरकरूपं भवेत्। यथा एतादृशम् अध्यात्मजीवनं शिखा यज्ञोपवीतादिधारणसहितं तिलकधारणादिसहितं जीवनम् अस्मत्कृते सुखं लौकिकानां केषाञ्चित् नगरवासिनाम् अन्येषां कृते तत् दुःखरूपम्। एकमपि दिनम् एकमपि घण्टात्मकं कालं ते तादृशजीवने भवितुं नार्हन्ति, नेच्छन्ति, न कर्तुं पारयन्ति, शक्नुवन्त्यपि न। अतः नरकस्वर्गसंज्ञे वै पापपुण्ये द्विजोत्तम वस्त्वेकमेव दुःखाय सुखाय ईर्ष्यापगमाय च। नरकस्वर्गसंज्ञे पापपुण्ये, पापं पुण्यं विदिच नरकं पापं स्वर्गं पुण्यं वस्तु एकमेव, परन्तु तदेव सुखाय भवति तदेव दुःखाय। यद् दुःखाय भवति तत् नरकं, यत् सुखाय भवति तत् स्वर्गम्। अतएव लोकेपि आहा स्वर्गसुखम् इत्येवं रूपेण भावयामः। तदेव योगी वर्तते, तत्कृते तु एतादृशम् अस्माकीनम् एतादृशं जीवनं दुःखरूपं। सः दिनमपि एकमपि अत्र वसितुमेव नेच्छति, काननम् अरण्यप्रदेशादिकं निर्गच्छति एतस्मात्। अतः वस्तु एकमेव दुःखाय सुखाय अपि भवति। सुखाय ईर्ष्यापगमाय, अहङ्कारापगमाय, असूयापगमाय भवति। नाम असूयादिकं निखिलमपि एतत् लौकिकशरीरादि आधारेणैव खलु भवति। अहं मदीय शरीरगत जात्यादि धर्माधारेणैव असूयां प्रकाशयामि अन्यत्र। यदा तादृश भावः अपगच्छति तदानीं तु ईर्ष्या अपगता, दुःखमपि सुखरूपं भवति। वदन्त्यपि मत्कृते एतादृश विषयेषु दुःखं न भवति, यतोहि अहं तु तमपि एवं रूपेणैव भावयामि। अतः तत्तादृशेषु विषयेषु मत्कृते भेदबुद्धिर्न भवति इत्यपि उपपादयामः। अतः यावत् संकुचित भावः आयाति तावत् सुखादिकमपि तत्तदन्तराले एव भवति, विस्तारितो न भवति। कोपाय च यतस्तस्मात् वस्तु वस्त्वात्मकं कुतः। एकमेव वस्तु, तत् मत्कृते दुःखाय भवत्कृते सुखाय, तर्हि तद् वस्तु वस्त्वात्मकं सुखरूपमिति कथं वक्तुं शक्यते? मोबैल् यन्त्रं मत्कृते सुखाय भवत्कृते दुःखाय, तर्हि तद् वस्तु मोबैल् सुखरूपम् इति कथं स्यात्? वस्तु सुखात्मकं मोबैल् इति कथं स्यात्? यानं सुखात्मकम् इति कथं स्यात्? केषाञ्चित् कृते यानं सुखरूपमेव न भवति, सर्वथा दुःखरूपम्, अधिरोढुमेव नेच्छन्ति। ये परम्परिव्राजकाः पादगामिनः व्रतिनः ते, तेषां कृते यानारोहणादिकं दुःखरूपं भवति। अतः यानं सुखरूपम् इति कथं स्यात्? तत् सुखरूपमपि दुःखरूपमपि, भवत्कृते दुःखरूपं मत्कृते सुखरूपं, मत्कृते सुखरूपं भवत्कृते दुःखरूपं, अन्यस्य कृते दुःखरूपम्। अतः वस्तु वस्त्वात्मकं कुतः, कथम् एतद् वस्तु एतत् स्वरूपमेव इति कथं स्यात्?
अतः वस्तु उभयात्मकं सुखरूपमपि वर्तते दुःखरूपमपि वर्तते मत्कृते सुखरूपं भवत्कृते दुःखरूपम् मत्कृतेपि इदानीं दुःखरूपम् अनन्तरं सुखरूपम् इत्यपि अस्ति बाल्ये वयसि तत् सुखरूपं वयस्क अवस्थायां वृद्धावस्थायां तत् सुखरूपम् इदानीं दुःखरूपं तदपि वर्तते सुखदुःखाद्येकान्तरूपेण वस्तुनः वस्तुत्वं कुतः एतत् सुखरूपमेव दुःखरूपमेव इति वस्तुनः तस्य वस्तुनः सुखत्वं स्वरूपं दुःखत्वं स्वरूपमिति कथं स्यात् न भवत्येव तदेकान्तता पुण्यपापकृता सुखरूपं मत्कृते इति चेत् पुण्याधारितं दुःखरूपं मत्कृते इति चेत् पापाधारितम् एवम् अनेकपुरुषापेक्षया कस्यचित् सुखमेव दुःखरूपं भवति कस्यचित् दुःखरूपं भवति तदेव उपपादितम् इति अनवस्थां प्रतिपाद्य एकस्मिन्नपि पुरुषे न व्यवस्थितम् एकस्मिन्नपि पुरुषे तत् व्यवस्थितं नास्ति तदेव प्रीतये भूत्वा पुनर्दुःखाय जायते इदानीं सुखरूपम् अनन्तरं दुःखरूपं कालान्तरे तदेव कोपाय यतः प्रसादाय च जायते एतस्मिन् काले ऐस्क्रीम् कोपाय दुःखाय ग्रीष्म ऋतौ तदेव सुखाय प्रीतये भवति इदानीं शीतजलं दुःखाय ग्रीष्म ऋतौ शीतजलं सुखाय इदानीं शीतजलम् आगच्छति चेत् दुःखाय भवति ऐस् वाटर् मास्तु मास्तु इत्येवं रूपेण वदामः तस्मात् दुःखात्मकं नास्ति न किञ्चित् सुखात्मकम् एकमेव वस्तु सुखात्मकं दुःखात्मकम् इत्येवं रूपेण लोके किमपि नास्त्येव इति विष्णुपुराणम् उपपादयति पुराणरत्नम् इति सुखदुःखात्मकं सर्वस्य वस्तुनः कर्म कृतं न वस्तुस्वरूपकृतम् कर्मकृतमेव एतत् स्वरूप अतः कर्मावसाने तत् अपैति कर्मकृतं तत् कर्म अपगतं चेत् सुखात्मकत्वं दुःखात्मकत्वम् अपगच्छति केवलं एषः आत्मा इत्येव भवति तस्य स्वरूपं किं चेत् शेषत्वं किं शेषत्वं भगवच्छेषत्वं यत्तु सर्वं परवशं दुःखम् इत्युक्तं खलु सर्वम् आत्मवशं सुखम् इति विजेते तदुक्तं तत् परमपुरुषव्यतिरिक्तानां परस्परशेषशेषिभावाभावात् तद्व्यतिरिक्तं प्रतिशेषतात्खमेव इत्युक्तम् परमपुरुषव्यतिरिक्तानां परस्परशेषशेषिभावाभावात् परमपुरुषव्यतिरिक्तप्रपञ्चः तत्र कुत्रापि शेषशेषिभावः नास्ति शेषशेषिभावः केवलं परमपुरुषेण सह वर्तते अतः तद्व्यतिरिक्तं प्रतिशेषता नाम परमपुरुषव्यतिरिक्तं प्रतिशेषता दुःखाय परमपुरुष भिन्नं प्रति शेषता भगवद् भिन्न सामान्य पत्नी पुत्रादि शेषता दुःखाय परमपुरुष शेषता दुःखाय न भवति सेवाश्ववृत्तिराख्याता यत्रापि असेव्य सेवाश्ववृत्ति सेवाश्ववृत्तिराख्याता सत्यम
यस्य सेवा न करणीया तस्य सेवा भवति चेत् तत्र स्ववृत्तिः। यस्य सेवा अवश्यमेव गुरोः कार्या तदानीं सा सेवा स्ववृत्तिः न भवति। माता शिशोः सेवां करोति, सा स्ववृत्तिर्वा? परमवात्सल्यभूयुष्टा सा स्वशिशोः पत्न्यादीनां पुत्रादीनां पोषणं करोति, सेवां करोति, सा सेवा स्ववृत्तिः न। इष्टे सेवा सा अत्यन्तं वात्सल्येन इच्छापूर्वकं यत्र भवति तत्र सा सेवा स्ववृत्तिः न। यत्र प्रबलेच्छापूर्विका सेवा न भवति तत्रैव स्ववृत्तिः। अनधिकारिणी सेवा स्ववृत्तिः स्ववृत्तिः। असेव्य सेवा स्ववृत्तिः। सहि आश्रमैः तथा उपास्यः समस्तैरेक एव तु सर्वैः आत्मयाथात्म्यवादिभिः सेव्यः सहि परमपुरुषः सर्वैः आश्रमैः। यस्मिन् यस्मिन् आश्रमे वर्तन्ते सर्वैः, यस्मिन् यस्मिन् वर्णे वर्तन्ते तैः सर्वैः अपि सः एक एव सेव्यः परमपुरुषः एव सेव्यः पुरुषोत्तमः नारायणः एव सेव्यः। तद्विषयक सेवा स्ववृत्तिः न भवति। सर्वशेषिणः सेवा स्ववृत्तिः न भवति। मच्छेषी कश्चित् अस्ति चेत् तस्य सेवा मत्कृते स्ववृत्तिः न भवति। मच्छेषी भवच्छेषी सर्वस्य शेषी सः परमपुरुषः, अतः तस्य सेवा असेव्य सेवा नास्ति, अतः स्ववृत्तिः न। असेव्य सेवायामेव स्ववृत्तिराख्याता इत्येवं रूपेण उपपादितम्। मनुस्मृतेः पूर्वपरादिकं निखिलमपि आलोकयामः तदानीम् एतादृशः क्लेशः न भवति। अतः परमपुरुषः स्वतः एव गीतायां भक्तिमान् च यो व्यभिचारेण यः अव्यभिचारेण मां सेवते केन भक्तियोगेन सेवते अतिशायित प्रीत्या सेवते। अतिशायित अव्यभिचरित प्रीत्या परमपुरुषस्य सेवादिकं दिव्यमंगल विग्रह सेवादिकं चक प्रभृतयः सर्वेपि कुर्वन्ति, अतः सा सेवा स्ववृत्तिरूपा न भवति। इष्टसेवा अहमहमिकया कुर्वन्ति, अहम् अहम् इत्येवं रूपेण गच्छन्तः किंकरवाणी किंकरवाणी इत्येवं रूपेण विचिन्त्य सार्वकालिक रूपेण सर्वेपि समेत्य समुदित रूपेण सेवादिकं कुर्वन्ति। कश्चित् पारायणादिना सेवते, कश्चित् आराधनादिना सेवते, कश्चित् अर्घ्यपाद्यादि समर्पणेन, कश्चित् चामरव्यजनादि समर्पणेन, अन्यः कश्चित् तस्य भगवतः उत्सवादि यात्रादि समर्पणेन विभिन्न रीत्या, केचन तु मैनेजमेंट रीत्या, केचन तु पाकादिना परमपुरुषस्य कृते सेवादिकं कुर्वन्ति। अतः अहमहमिकया क्रियमाणा सा सेवा, प्रीत्यतिशयेन क्रियमाणा सा सेवा, परमपुरुष शेषतैकस्वभावेन क्रियमाणा सा सेवा स्ववृत्तिरूपा न भवति, अपि तु स्वरूपरूपा भवति। अतः परमपुरुषः भक्ति स्वतः माञ्चयो व्यभिचारेण भक्ति योगेन सेवते।
अत्र अस्ति वाक्यम् स गुणान् समतीत्यैतान् ब्रह्म भूयाय कल्पते एतान् गुणान् सांसारिकान् सत्त्वरजस्तमो रूपान् अतीत्य ब्रह्मरूपाय ब्रह्मस्वरूपाय ज्ञानस्वरूपाय ब्रह्मैकशेषत्वरूपाय कल्पते। सा सेवा एव भक्तिरूपा सेवा, परभक्तिरूपा सेवा, परमभक्तिरूपा सेवा। तादृश सेवया एव परमपुरुषं यशः आप्नोति, ब्रह्मविदाप्नोति परम्। भक्तिरूपापन्नं ज्ञानं ब्रह्मवित् ब्रह्मज्ञानी एवं विद्वान् अमृत इह भवति। एतादृशं परमपुरुषम् अत्रैव भक्त्या प्राप्य अत्रैव ब्रह्मस्वरूप नाम अत्रैव सुखेन भवति। सः शेषत्वस्वरूपं भगवन्तम् अवगत्य अत्रैव टेन्शन् रहितः भवति। प्रपञ्चे विद्यमानः एव प्रपञ्चसम्बन्धरहितः इव भवति। संबंधस्तु यावत्पर्यन्तं शरीरं न गच्छति तावत्पर्यन्तं तु न भवत्येव। तथापि अत्रैव ब्रह्मविदिव भवति, ब्रह्मवेद ब्रह्मैव भवति इत्यादिषु वेदनशब्देन तदेव ध्यानं वेदनं ज्ञानं भक्तिरूपापन्नं ज्ञानं तदेव उच्यते। यमेवैष वृणुते तेन लभ्यः। एतादृशः परमपुरुषः, सः परमपुरुषः एतस्य वर्णनं करोति चेदेव प्राप्तिः भवति। अहं भक्त्या पूर्णरूपेण प्रपन्नोऽस्मि इति कृत्वा परमपुरुषः एनं वृणोति स्वीकरोति इत्येव न, सः स्वीकरोति चेत् एषः तेन वृतः, तेन लभ्यः इति विशेषणात्। यमेवैष वृणुते इति भगवता वरणीयत्वं प्रतीयते, वरणीयश्च प्रियतमः। वरणीयत्वम् उक्तं, वरणीयत्वं वरणीयः चेत् किं, प्रियतमः एव वरणीयो भवति। लोकेऽपि एवमेव। यस्य भगवति अनवधिकातिशय प्रीतिर्जायते सः भगवता वरणीयो भवति, स एव भगवतः प्रियतमः, अतः भगवतः वरणीयः सः भवति। तादृशप्रियः एव परमपुरुषस्य कृते इष्टः। प्रियो हि ज्ञानिनोत्यर्थम् अहं स च मम प्रियः। तदेव तत्र गीतायामपि उपपादितम्। तस्मात् परभक्तिरूपापन्नमेव वेदनम् तत्त्वतो भगवत्प्राप्ति साधनम्। परभक्तिरूपापन्नं यत् वेदनं वर्तते, ज्ञानं वर्तते, भक्तिरूपापन्नं ज्ञानं यद्वर्तते, प्रीत्यतिशायितं ज्ञानं यद्वर्तते, तदेव भगवत्प्राप्ति साधनम्। तदानीमेव भगवान् एतस्य वर्णनं करोति। एतादृशः ज्ञानी एव तत्कृते वरणीयो भवति। ज्ञानी एव परमपुरुषस्य वर्णनं करोति, तस्य अनुसन्धानं करोति। तादृशज्ञानिनः ज्ञानी एव परमपुरुषस्य कृते अपि प्रियः भवति। अतः प्रियतमः भवति। तस्मात् तत्त्वतो भगवत्प्राप्ति साधनं यथोक्तं भगवता द्वैपायनेन मोक्षधर्मे व्यासेन सर्वोपनिषद् व्याख्यान रूपम् इदं व्याख्यानम् उपपादनम्। न सन्दृशे तिष्ठति रूपमस्य न चक्षुषा पश्यति कश्चनैनम्
भक्त्या च धृत्या च समाहितात्मा ज्ञान स्वरूपं परिपश्यतीह। उपनिषदेपि अस्ति खलु, सन्दृश तिष्ठति रूपमस्य न चक्षुषा पश्यति हृदा मनीषा मनसाभिक्लुप्तो य एनं विदुरमृतास्ते भवन्ति। हृदा मनीषा तदेव भक्त्या धृत्या च समाहितात्मा मनसा अभिक्लुप्तः अयमेव एवमेव तच्छेषः एव अहम् अत्यंत प्रिय रूपेण परमपुरुषः यदा सेव्यः भवति तदानीमेव सः ज्ञानी परमपुरुषस्य कृते प्रियो भवति। एतादृश चक्षुरादि साधनेन परमपुरुषस्य ज्ञानं न भवति। न सन्दृशे तिष्ठति रूपमस्य एतत् एतावत् इत्थमेव इत्येवं रूपेण तदीयं रूपं न गृहीतं भवति। येनं कश्चिदपि चक्षुषा न पश्यति चक्षुषा भक्तिः धृतिः श्रद्धा शास्त्रानुगुणं परिज्ञानं विवेकादिकं निखिलं भवति चेदेव एषः परमपुरुषं ज्ञानस्वरूपरूपं तं परमात्मानं सर्वतः पश्यति, विश्वरूपिणं तं परिपश्यति। परितः पश्यति, परिपश्यति, सर्वतः तं द्रष्टुं शक्नोति, सर्वतः तं द्रष्टुं शक्नोति, सर्वस्मिन्नपि तं द्रष्टुं शक्नोति, सर्वमात्मैवाभूत् इत्येवं रूपेण भवति। तेन कं पश्येत् केन केन विजानीयात् सर्वमात्मैव भूत् येषाम्। धृत्या समाहितात्मा भक्त्या पुरुषोत्तमं पश्यति साक्षात्करोति प्राप्नोति। धृत्या गृहीतात्मा ग्रहणं करोति, समाहितात्मा सम्यक् परमपुरुषम् आहितः भूत्वा आत्मानं पश्यति। समाहितः मनसा पूर्णरूपेण तं ध्याने चित्ते गृहीत्वा तस्य अनुसन्धानं करोति, साक्षात्करोति प्राप्नोति। सः उक्तं खलु वाक्यं, भक्त्या त्वनन्यया शक्यः। अनन्यभक्त्या नाम ध्यानं प्रीतिरूपापन्नं ज्ञानं परमपुरुषस्य तैलधारा विषयकं तैलधारावदविच्छिन्न स्मृतिसन्ततिरूपं ज्ञानं यद्वर्तते तत् अनन्यभक्तिरूपापन्ना भवेत्। लौकिके अन्यत्र कुत्रापि ईषदपि ज्ञानम् अन्यत्र वर्तते, तथापि तत् ध्यानं परमपुरुषसाधकं न भवति। योगी भवेदेषः सततं परमपुरुषयुक्तः भवेत्, परमपुरुषचिन्तनशीलः भवेत्। Your battery is running low. शास्त्री भक्तिश्च ज्ञान विशेष एव इति सर्वम् उपपन्नम्। भक्तिः किमिति चेत् ज्ञानमेव, ज्ञान विशेषः एव। प्रीत्यतिशयितज्ञानम् इति सर्वम् उपपन्नम्। एतस्माद् उपरि अन्यत् किमपि उपपादनीयमेव नास्ति। अतः
पूर्वाचार्यैः सर्वैः उपपादितरीत्या यदिदं प्रतिपादितं तत् ये परं गरीयांसः विद्वांसः विमत्सराः वर्तन्ते ते एव गृहीतुम् अर्हन्ति। अन्यत् किमपि पृष्ठभूमौ सिद्धान्तान्तर विषयक ज्ञानादिकं वर्तते तदाधारेण पश्यन्ति मत्सर सहिताः भवन्ति मात्सर्य भूयिष्ठाः भवन्ति तैः एतत् गृहीतुं न शक्यते। अतः प्रार्थना कृत्वा उपपादयन्त्यपि आचार्याः। सारासार विवेकज्ञाः गरीयांसो विमत्सराः। इदं सारम् इदम् आसर असारम् इत्येतस्मिन् विषये येषां कृते स्पष्टं ज्ञानं सम्यक् ज्ञानं विवेकज्ञानं वर्तते ते तादृशाः ज्ञानिनः गरीयांसः मत्सररहिताः ब्राह्मणाः एव ज्ञानिनः एव केवलं प्रमाणतन्त्राः प्रमाणमेव तन्त्ररूपेण उपादाय ये परं राजन्ते तत्तादृशाः एव एतादृशम् अर्थतत्त्वं गृहीतुमर्हन्ति। यतः बहवः प्रमाणतन्त्राः लोके वर्तन्ते इति कृत्वा मया अयं वेदार्थसङ्ग्रहः कृतः। प्रमाणतन्त्राः विमत्सराः गरीयांसः विद्वांसः वर्तन्ते ते कदाचित् मदीयम् इदम् उपपादनादिकं निखिलमपि स्वीकुर्युः अतः अयं वेदार्थसङ्ग्रहः आसेन मया कृतः इति आचार्याः अन्ते उपपादयन्ति। सारासार विवेकज्ञा गरीयांसो विमत्सराः प्रमाणतन्त्राः सन्तीति कृतो वेदार्थसङ्ग्रहः। सारासारं गृहीत्वा सर्वथा अनुसन्धानं कर्तुं योग्याः वर्तन्ते इति कृत्वा तेषां कृते अयं वेदार्थसङ्ग्रहः कृतः विरचितः। ये परमन्ये केचन अहङ्कारिणः भवेयुः अन्यभाव अभिष्वक्ताः भवेयुः ते कदाचित् प्रमाणतन्त्राः न भवन्ति इति कृत्वा तेषां कृते अयं वेदार्थसङ्ग्रहः आदररूपः न भवेत्। परन्तु विमत्सराः गरीयांसः विद्वांसः वर्तन्ते ते गृह्णीयुः इति दृष्ट्या एव दासेन अयं वेदार्थसङ्ग्रहः समारचितः इति श्रीभगवद्रामानुजविरचितः वेदार्थसङ्ग्रहः सम्पूर्णः। अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। कल्याणनिधये विष्णवे नमः। परं ब्रह्मैवाख्यं सरलितत्परोपाध्यात्मिकमिति श्रुतिन्यायाभेदं जगति विततं मोहनमिदं तमो जिज्ञापास्तं सहि विजयते यामुनमुनिः। हरियेन्द्दास